ओ, आ ब्रह्मलोगादशेषाद् आलोकलोकपर्वताद् ये सन्ति ब्रह्मज्ञा देवाः तेभ्यो नित्यम् नमाम्यहम् ॐ श्रीनाथादिगुरुत्रयम् गणपतिम् पीठत्रयम् भैरवम् सिद्धयुगम् वडुगत्रयम् पदयुगम् दुरीक्रमम् मण्डलम् विराज चतुष्कषष्टिनवगम् विरादलीपञ्चकम् श्रीमन्मालिनीमन्द्रजासहितम् वन्दे गुरोर्मण्डलम् ॐ आं ह्रीं श्रीं ऐं क्लीं सौः

ॐ वशिनी नमः ॐ वैश्याय नमः ॐ वरिष्ठाय नमः ॐ वाग्विचक्षणाय नमः ॐ चित्तशुद्धिकराय नमः ॐ श्रीमते नमः ॐ चैत्राय नमः ॐ चित्रशिखण्डिजाय नमः ॐ बृह्रथाय नमः ॐ बृहद्भानरे नमः ॐ बृहस्पदये नमः ॐ अभीष्टदाय नमः ॐ सुराश्रयाय नमः ॐ सुराराध्याय नमः ॐ सुरकार्य नमः ॐ गीर्वाणपोषकाय नमः ॐ धन्याय नमः ॐ गीष्पदये नमः ॐ गिरीशाय नमः म् अनघाय नमः ॐ धीवराय नमः ॐ धिषणाय नमः ॐ दिव्यपूिताय नमः ॐ देवपूजिताय नमः ॐ धनुर्धराय नमः ॐ दैत्यहन्द्रे नमः ॐ दयासाराय नमः ॐ दयाकराय नमः ഓം ദാരിദ്ര്യനാശനായ ദാരിദ്ര്യനാശന ഓം ധന്യായ നമ ഓം ദക്ഷിണായ നവാ ഓം ധനുർമീനാധിപായ ഓം ദേവായ ഓം ദം ധനുർബാണധരാ ഓം ഹരേ നമ ഓം अङ्गिरो वर्षसञ्जाताय नमः ॐ अङ्गिरकुलसम्भवाय नमः ॐ सिन्धुदेशाधिपाय नमः ॐ धीमते नमः ॐ स्वर्णकायाय नमः ॐ चतुर्भुजाय नमः ॐ हेमाङ्कताय नमः ेमबभुषे नमः ॐ हेमभूषणभूषिताय नमः ॐ पुष्यनाथाय नमः ॐ पुष्यरागमणिमण्डनमण्डिताय नमः ॐ काशपुष्पसमानाभाय नमः ॐ इन्द्राजमरसङ्गपाय नमः ओम् अधमानबलाय नमः ॐ सप्तगुणसम्बन्निभावस्सवे नमः ॐ भूसुराभीतदाय नमः ॐ भूर्यशते नमः ॐ पुण्यविवर्धनाय नमः ॐ धर्मरूपाय नमः ॐ धनाध्यक्षाय नमः ॐ धनदाय नमः धर्मपालनाय नमः ॐ सर्ववेदार्थतत्त्वज्ञाय नमः ॐ सर्वाभक्दीवारकाय नमः ॐ सर्वपापप्रशमनाय नमः ॐ सुमतानुकथामराय नमः ॐ ॐग्वेदपालकाय नमः ृक्षराशिमार्गप्रचारवती नमः ॐ सतानन्दाय नमः ॐ सत्यसन्ताय नमः ॐ सत्यसङ्कल्पमानसाय नमः ॐ सर्वागमज्ञानाय नमः ॐ ब्रह्मपुत्राय नमः ॐ ब्राह्मणेशाय नमः ॐ ब्रह्मविद्याविशारकाय नमः ॐ समानाधिकनिर्मुक्ताय नमग ॐ सर्वलोकभशङ्कटाय नमः ॐ ससुरासुरगन्धर्ववन्दिताय नमः ॐ सत्यभाषणाय नमः ॐ बृहस्पदये नमः ॐ सुराचार्याय नमः ॐ दयावती नमः ॐ शुभलक्षणाय नमः लोकत्रय लोकत्रयगुरवी नमः ॐ श्रीमती नमः ॐ सर्वदाय नमः ॐ सर्वदोगिभवी नमः ॐ सर्वेश्वराय नमः ॐ सर्वदाय नमः ॐ സർതുഷ്ടാ നമ ഓപൂജിതീർഘദണ്ഡ നമസ്കാരം നിർലജ്ജോ ഗുരുസരീരമുരുവ്യോ നിവേദ स्वस्ति प्रजाभ्यः परिपालयन्ता धर्मेण मार्गेण महिम् महिषा ब्राह्मणेभ्यः शुभमस्तु नित्यम् लोगा समस्ता सुखिनो भवन्तु योगा समस्ता सुखिनो भवन्तु योगा समस्ता सुखिनो भवन्तु ओम् असतो मा तमसो मा ज्योतिर्गमय नृत्योर्मा अमृतम् गमय ॐ पूर्णमद ॐनमिदम् पूर्णात् ॐ पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते शान्ति शान्ति शान्तिः ॐ त्रिपुरामराय त्रिभुरामरायाम् त्रिभुरामरायाम् पाहि मा हरि ओं रे मायाम् हरि ओं रे मायाम् हरि ओं रे माया म् ॐ तदक्षि गुरुभ्यो नमः